अरे गीते त्वं मम गृहम् आगता अतिशोभनम्। वस्तुतः अहम् अन्तर्जाल विषयस्य महत्त्वम् अवगन्तुं भवत्याः साहाय्यम् इच्छामि। अवश्यं पितृव्य, अहम् अत्र भवतः सहायतायै मार्गदर्शनाय एव आगतास्मि। पश्य गीते, यदा अहम् रेलयानेन गच्छामि तदा बहु काठिन्यं सम्मुखीकरोमि। एतदर्थं नगरं गन्तुं मया सुदीर्घा रेलयानस्य यात्रा विधीयते। तदनु यात्रानुमतिपत्राय लम्बायमानायां पङ्क्तौ भूरिहोराभ्यः प्रतीक्षां कर्तुं विवशी भवामि। ततश्च अहं शस्यानां मूल्यम् अवगन्तुं प्राशासनिककार्यालये सुदीर्घावधये सविषादं प्रतीक्षां करोमि। हे पितृव्य, किम् इदमेव समस्या अस्ति? इदं कठिनं नास्ति। भवान् रेलयान यात्रापत्र प्राप्तुं सहैव सस्यानां मूल्य ज्ञातुमपि अन्तर्जालस्य उपयोगं कर्तुं शक्यते। किम् इदं सम्भाव्यते? कृपया मां दर्शयतु यद् कथम् इदम् अहं कर्तुं शक्नोमि। सम्यक्, अहं पश्यामि। वदामि च यत् भवान् निज गृहे एव सस्यानां मूल्यं कथं प्राप्तुं शक्यते, अथ च रेलयात्रापत्रं कथं पञ्जीकर्तुं शक्यते। गीते, इदं बहु शोभनं यद् अहं गृह एव स्थित्वा सस्यमूल्यं ज्ञातुम् अन्तर्जालस्य उपयोगं कर्तुं प्रभवामि। निश्चितरूपेण पितृव्य, अत्र अन्तर्जालं भारतस्य कृषकेभ्यः बहु लाभकरो भविष्यति। किं सत्यं? कृपया वदतु यद् अहं निजलाभाय अन्तर्जालस्य उपयोगं कथं कर्तुं पारयामि। अवश्यं पितृव्य, सर्वप्रथमम् अहं वदामि यत् भारतीयकृषिमन्त्रालयः कृषकाणां सहायतायै कथम् अन्तर्जालस्य उपयोगं करोति। भवान् पश्यति यत् भारतस्य 70% जनसंख्या ग्रामीणक्षेत्रेषु वसति, अथ च कृषिसम्बद्धकार्येषु निर्भरा वर्तते। कृषिक्षेत्राणां महत्त्वपूर्णानि कारणानि कृषिसहकारिताविभागः, भारतसर्वकारस्य कृषिमन्त्रालयः नियमिततया कृषिसांख्यिकी एकत्रीकरणं करोति, तस्य संरक्षणं करोति, अथ च पोर्टल् इति अन्तर्जालीयप्रणाल्याः www.ekmarket.nic.in माध्यमेन हितधारकाणां कृते सुलभं निर्माति। अस्याः प्रणाल्याः द्वारा कृषकाः राष्ट्रव्यापी आपणसूचना प्राप्तुं शक्यन्ते। एकेन सामान्य अन्तर्जालसम्पृक्तसुविधया सुकरेण विभिन्नोत्पादकानां दैनिक आपणमूल्यप्राप्तिः क्रयं विक्रयसम्बद्धनिर्णयाः कर्तुं शक्यन्ते। एताः सूचनाः हिन्दी, आङ्ग्ल, पञ्जाबी, तेलुगु, तमिल, अन्यासु भारतीयभाषासु प्राप्तुं शक्यन्ते। कृपया मां दर्शय यत् अनेन अन्तर्जालेन राज्यस्य आपणे तण्डुलानां मुक्तमूल्यं कथं ज्ञातुं शक्नोमि। अवश्यं, केवलं एते चरणाः एव अनुपालय। प्रथमं एक् मार्केट् नेट् इत्यस्य पृष्ठं वेब् पृष्ठम् उद्घाटय। यदि भवान् उत्तरप्रदेशे तण्डुलानां मूल्यं ज्ञातुम् इच्छति तर्हि प्रदर्शिते पृष्ठे आपण बुलेटिन खण्डे निर्दिष्टा वस्तुः तिथिदिनमूल्योपरि नुदतु। यदा भवान् नोदनं करिष्यति तदा नूतनपृष्ठम् उद्घाटयिष्यति, आगमिष्यति च। पृष्ठेऽस्मिन् वर्ष मासं चिनुत यस्य शस्यस्य विषये ज्ञातुम् इच्छति, तदनन्तरं राज्यस्य नाम चयनं विकल्पम् आगमिष्यति। सूच्यां राज्यस्य नाम चिनुत। अत्र वयम् उत्तरप्रदेशस्य चयनं कुर्मः। राज्यस्य चयनं कृत्वा एकतः पेटिका प्रकटयिष्यति यत्र जिन्स् इति प्रणाली चिनुत। वस्तूनां सूच्यां भवान् तण्डुल उपरि नुदतु। एकवारं तण्डुल चित्वा सब्मिट् बटन् इत्यत्र नुदतु। चयनितमासस्य विविधतारिकानां कृते उत्तरप्रदेशस्य कृष्यापणे तण्डुलानां मूल्यविवरणं द्रक्ष्यामः। किम्
अहमपि अन्तर्जालीय फलकेषु क्षेत्रापण सूचनाः प्राप्तुं शक्नोमि। यदि भवान् आपण प्रेरणालिषु क्षेत्रापण वस्तुः मूल्यं ज्ञातुम् इच्छति तर्हि बुलेटिन् इति खण्डे मार्केट् वाइज कमोडिटी वाइज डेली रिपोर्ट नुदतु। लिंक इति नोदयित्वा एकं पृष्ठम् आगमिष्यति। तत्र तिथि पञ्जिका उपरि दिनाङ्कं चिनुतु। तदनन्तरं राज्यनाम सूची आगमिष्यति। सूचीतः राज्यनाम चिनुतु। अत्र उत्तरप्रदेशः चितः। तदा सबमिट इति पिञ्जः नुदतु। पटले जवनिकायां वा आपणसूची आगमिष्यति। यस्य आपणस्य मूल्यं ज्ञातुं भवान् इच्छति तस्य पेटिका समीक्ष्य सबमिट पिञ्जः नुदतु। यदि भवान् एकतोधिक राज्यानां चयनं करोति तर्हि CTRL इति पिञ्जः नोदयित्वा राज्यानां नोदय। आपणानां विस्तृत विवरणं प्रदर्शयिष्यति। अधुना त्वम् अस्याः प्रणाल्याः उपयोगं कृत्वा पञ्जाबराज्ये शस्य प्रवर्तितं मूल्यं ज्ञात्वा पश्य। अवश्यम् अहं प्रयासं करोमि। स्टेप् 1 www.eggmarknet.nic.in इति संकेतम् उद्घाटयतु। स्टेप् 2 ततः वेव फलकस्य अन्तरे दिनाङ्कानुसारि प्रदत्त विशिष्ट सस्यानां मूल्यसूचीस्थले नुदतु। स्टेप् 3 ततः मासं वर्षं राज्यं च चिनोतु। स्टेप् 4 तदनु खाद्यान्नवस्तूनि प्रचिनोतु। स्टेप् 5 ततः सबमिट इति संकेतं नुदतु। तत्पश्चात् परिणामः प्रकाशयिष्यते। शोभनम् अधुना भवान् अधिगतं यत् शस्य आपणे प्रवर्तित मूल्यं कथं प्राप्येत्। भवान् अन्तर्जाल प्रणाल्याः उपरि उपलब्धाः अन्य विकल्पाः अन्वीक्षणं कर्तुम् अपि शक्नोति। साम्प्रतिके काले बहवः प्रणाल्याः समुपलब्धाः वर्तन्ते याभिः वर्तमान भूतकालिकी सूचनाः अपि वयं प्राप्तुं शक्नुमः। एतासु निम्न प्रणाल्याः वर्तन्ते www.weatheronline.in अथवा www.weatherforecastmap.com। भारतदेशे भूविज्ञान मन्त्रालयस्य अन्तर्गतं समाविष्टः ऋतुविज्ञान विभागः ऋतुसम्बद्ध पर्यवेक्षकाणां ऋतु अनुमानाय च उत्तरदायी वर्तते। सम्पूर्ण संख्याः आकलनं www.imd.gov.in इति प्रणाल्यां समुपलब्धा वर्तते। ऋतुविभागीय सूचनाम् अन्वेष्टुम् एते चरणाः वर्तन्ते। अहम् एतस्माद् अन्तर्जालीय फलकात् सूचनाः कथं प्राप्तुं शक्नोमि? सरलतया केवलम् अधोलिखिताः चरणाः अनुसरेत्। प्रथमः एड्रेस बार इत्यत्र प्रणाल्याः नाम लिखतु। पटलम् आगच्छति। यदि भवान् हिन्दीभाषायां द्रष्टुमिच्छति तर्हि पृष्ठे दक्षिणदिशि प्रस्तुता हिन्दीभाषा चिनुतु। अत्र पृष्ठोपरि वामहस्ते विविधाः सूचनाः प्रदत्ताः यान् भवान् प्राप्तुं शक्यते। ऋतुविभागीये सूचनाम् अवाप्तुम् इण्डिया वेदर् इत्यत्र नुदतु। भवान् पुनः प्रणाल्याः उपरि www.indiaweather.gov.in इत्यत्र नुदतु। अधुना डिपार्टमेंटल वेबसाइट्स इत्यत्र गन्तुम् अत्र एकः टैब इति पिञ्जः नोदय। तदा स्वनगरं चिनुत। भवान् सम्बद्ध प्रणाल्यां पुनः प्रकटयिष्यति। उदाहरणार्थं वयम् अहमदाबादराज्यं चयनं कुर्मः। प्रणाल्याः पृष्ठे वामहस्ते विविधाः सेवाः ऋतुः वातावरणस्य पूर्वानुमानं जलपोत्रस्थात्र धीवरैः प्रबोधनं सप्ताहवधिकं ऋतुविवरणं प्रदर्शयिष्यते। अधिकाः सूचनाः अवाप्तुं सम्बद्ध लिंक इत्यत्र नुदतु। राज्यव्यापी ऋतोः सूचनां प्राप्तुं स्टेट फोरकास्ट इत्यत्र नुदतु। सप्ताहात्मिकी ऋतु विवरण पृष्ठं स्थापनार्थं वेदर रिपोर्ट इत्यत्र नुदतु।
अधुना भवते अस्याः प्रणाल्याः उपयोगं कृत्वा चेन्नई नगरस्य आगामि मासीय ऋतोः पूर्वानुमानं सूचनाम् अवाप्तुम् इति विषये वदतु। आम्, अहं स्वयं प्रयासं करोमि। स्टेप 1 www.imd.gov.in स्टेप 2 इंडिया वेदर इत्यत्र नुदतु। स्टेप 3 ततः विभागीय वेव फलके नुदतु। तदनु चेन्नई इत्यत्र अपि नुदतु। स्टेप 4 फोरकास्ट इत्यस्मिन् प्रणोद्य आवश्यकतानुकूलं विकल्पं चिनोतु। एवमेव प्रकारेण गृहे पृष्ठे दर्शिताः लिंक इत्यत्र नोदयित्वा सूचनां प्राप्तुं शक्यते। किं भवान् जानाति यत् अन्तर्जालतः महासागरे मत्स्यालोडन संभावित क्षेत्राणां सूचना प्राप्तुं शक्नुमः? किं सत्यं? कथम्? भूविज्ञान मन्त्रालयम् अन्तर्गतं स्वयं प्रभावी संस्था भारत राष्ट्रिय महासागर सूचना सेवा केन्द्रस्य प्रणाली www.incois.gov.in इति पश्यतु। सूचनाम् अवाप्तुम् एते चरणाः वर्तन्ते। प्रथमः एड्रेस बार इत्यत्र www.incois.gov.in इति विषये टङ्कय। एकं पटलम् आगमिष्यति। मत्स्यालोडनस्य सम्भावितक्षेत्राणां सूचनां प्राप्तुम् एड्वाइजरी सर्विसेज पोटेंशियल फिशिंग जोन इत्यत्र गमय। तटवर्तिक्षेत्राणां पूर्वानुमानम् अन्वेष्टुम् एड्वाइजरी सर्विसेज खण्डान्तर्गतम् ओशियन स्टेट फोरकास्ट। राहुल, कथं भवान् त्वम् अत्र कथम् आयातः? ज्येष्ठा भगिनी, त्वमत्र पश्य अहं भृशम् उल्लासितोऽस्मि। अहं किमपि ज्ञातुमिच्छामि। पृष्ठे उपरि अग्रजे, किमहम् अन्तर्जालतः शिक्षासम्बद्धसूचनां प्राप्तुं शक्नोमि? अवश्यं रोहन्। अधोलिखित वेबसाइट चरणानि च अनुकरणीयानि। एतदर्थं प्रथमः चरणः www.shiksha.com वेबसाइट इत्यत्र गच्छतु। गृह टैब पिञ्जे सर्च बार इति प्रदत्तमस्ति। संस्थानस्य नाम, पाठ्यक्रमस्य नाम, यस्य विषये भवान् ज्ञातुम् इच्छति तत्र नुदतु। सहैव देश विदेश सूचनाम् अन्वेष्टुं विकल्पाः यथा स्टडी इन इंडिया अथ च स्टडी अब्रोड एते प्रदत्ताः। एमबीए टैब पिञ्जः विभिन्न एमबीए पाठ्यक्रमाणां संस्थानानां विषये सूचनाः प्रदत्ताः। भवान् विशिष्ट पाठ्यक्रम प्रस्तावित विशिष्ट परीक्षा संस्थानानां सूची द्रष्टुं शक्नोति। द्वादश कक्षा उत्तीर्य विधीयमानाः पाठ्यक्रमाः तत्र प्रदत्ताः। अधिक सूचनाम् अवाप्तुं सम्बद्ध लिंक पिञ्जः नोदय। टैब चिताः कैरियर सेंट्रल सर्वविधाः सूचनाः प्रस्तौति। टॉप इंस्टिट्यूट्स इति टैब पिञ्जः प्रयुज्य विभिन्न क्षेत्र सदृश एमबीए, बीई, बीटेक अथवा एलएलबी इत्येतानां श्रेष्ठ संस्थानानां गवेषणा कर्तुं शक्य। अधुना भवती शिक्षा प्रणाल्याः अनुप्रयुज्य बेंगलुरु नगरे शिल्पकला पाठ्यक्रमान् अन्वेष्टुं प्रयासः कुर्यात्। अवश्यम्, अहं प्रयासः करोमि। प्रथमः चरणः http://www.shiksha.com इति उद्घाटयतु। सर्वेषु पाठ्यक्रमेषु ड्रॉप डाउन मेन्यू इति नुदतु। साइंस, इंजीनियरिंग, आर्किटेक्चर इति चिनुत। सूचीतः नगरेभ्यः बैंगलोर चिनुत। प्रोसीड इति पिञ्जः चिनुत। वृत्ति अवसर सम्बद्ध सूचनाम् अवाप्तुं प्रत्यक्ष पटलस्य प्रयोगः।
अद्यस्तनीये काले सर्वासु प्रणालिषु समुपलब्धाः वर्तन्ते. उदाहरणार्थम् एताः प्रणाल्याः सन्ति www.employmentnews.com, www.naukri.com, www.timesjob.com इत्येताः. एताः प्रणाल्याः उपलब्धाः सन्ति याः केवलं ग्रामीण आपणेषु सूचनाः प्रददन्ति यथा इत्यत्र समाचारपटलस्य प्रयोगं कृत्वा वृत्त्यवसराः स्वीय वेब ब्राउजर अन्वेष्य www.employmentnews.com इति टङ्कय. गृहपृष्ठे महत्त्वपूर्ण सूचनानां लिंक पिञ्जानां युक्त बहुखण्डाः प्रदर्शयिष्यन्ति. निज सम्बद्ध केनापि लिंक इति पिञ्ज विषये अधिकसूचनां लब्धुं तत्र नोदय. विभिन्न विश्वविद्यालयानां महाविद्यालयानां द्वारा गृहीत परीक्षा परिणामाः प्रवेश सारणी द्रष्टुम् एडमिशन एंड रिजल्ट इत्यत्र गमय. वृत्त्यवसर सम्बद्ध विभिन्न सूचनाः प्राप्तुं कैरियर लिंक्स इत्यत्र गमय. शैक्षिक वैमानिक बैंकीय प्रशासनिक सेवा रक्षा अभियंत्री सम्बद्ध महत्वपूर्ण लिंक इति पिञ्जः नोदय. एम्प्लॉयमेंट न्यूज रोजगार समाचार इत्येतयोः ग्राहकार्थं गृहपृष्ठोपरि दक्षिणहस्ते प्रदत्त लिंक इत्यत्र गत्वा सूच्यां प्रदत्त आवश्यक पदानां अनुपालय. भवान् ई वर्जन टैब इति पिञ्जं नोदय. यूजर्स नाम पासवर्ड इत्येतयोः प्रयुज्य एम्प्लॉयमेंट न्यूज रोजगार समाचार इत्यस्य ई संस्करणं प्राप्तुं शक्नुमः. अधुना माम एम्प्लॉयमेंट न्यूज वेबसाइट इति प्रणाल्याः प्रयोगं कुर्वन् नूतन वृत्तस्य अन्वेषणं कृत्वा दर्शय. आम, पूर्ण विश्वासोऽस्मि यत् अहम् एतत् कर्तुं शक्नोमि. http://www.employmentnews.gov.in/udghatay. गृहपृष्ठे स्क्रोल कृत्वा च नवीनतम प्रशासनिक जॉब सूचनां वाप्तुम्. naukri.com वेबसाइट द्वारा वृत्त्यवसरं गवेषणम् एवं प्रकारेण भवान् प्रणाल्याः उपलब्ध अन्य महत्वपूर्ण विशेषतानां प्रयुज्य वांछित सूचनां प्राप्तुं शक्यते. अहं दर्शयामि यत् भवान् वृत्त्यवसर naukri.com साइट इत्यस्य प्रयोगं कर्तुं शक्नोमि. प्रथमः एड्रेस बार इत्यत्र www.naukri.com इति टङ्कय. भवान् वृत्त्यवसर नाम कौशलस्थान वृत्त्यः श्रेणी वांछित वेतन संधारणम् अन्वेष्टुं शक्यते. भवान् वृत्तिम् अन्वेष्टुं गृहपृष्ठे प्रदर्शिताः विभिन्नाः पद्धतयः अधः दर्शिताः. यदि भवान् नियोक्तारः अन्वेषयिष्यते तर्हि सर्च रिक्रूटर्स इत्यत्र गमय. अधिक परिष्कृत अन्वेषणाय फिल्टर इत्यस्य प्रयोगं कुरु. यदि भवान् स्वकीय व्यक्तिगत परिचयः प्रेषितुम् इच्छति तर्हि गृहपृष्ठे पोस्ट रिज्यूम इति पिञ्जः नोदय. रिज्यूम अपलोड इति सूचनाः प्रदत्ताः तदा इति कारय. यदि भवान् लॉगिन अथवा पंजीकृत कर्तुम् इच्छति तर्हि जॉब सीकर लॉगिन इत्यत्र गमय. प्रणाल्याः विशेषताः व्यक्तिगत सूचनाः लिखित्वा रिक्रूटर रीच अथवा कैरियर एडवाइस एतदर्थं फास्ट फॉरवर्ड इति टैब पिञ्जः टङ्कय. शिक्षा सम्बद्ध सूचनाः लब्धुं टैब इत्यत्र गमय. एषः भागः सहैव विदेशानां विभिन्न पाठ्यक्रमाणां सूचनाः संरक्षति. www.ruralnaukri.com प्रणालीद्वारा वृत्तिः अन्वेष्टुं वेबसाइट इत्यत्र गमय. वृत्ति उद्घाट्य ईमेल प्राप्य प्रयुज्य च स्वयं पञ्जीकारय. यदि भवान् स्वयं पञ्जीकरणं करोति तर्हि यूजरनेम पासवर्ड इत्यस्य प्रयोगं कृत्वा वेबसाइट प्रणाल्याः वामहस्ते मेंबर लॉगिन क्षेत्रे गमय.
प्रवर्त्यमाणे नूतन वृत्त्य विवरणम् अवाप्तुम् वेकेन्सीज इति पिञ्जः नोदय। पदसंस्थाः स्थानम् अंकितम् भविष्यति। वृत्ति अप्राकृतिक साक्षात्कार परामर्श व्यक्तिगत सूचना रेज्यूम इति विज्ञापन सम्बद्ध विभिन्न सेवाः प्राप्तुम् वेबसाइट प्रणाल्याः एम्प्लॉयीज सर्विसेज इति क्षेत्रे नोदय। अधुना www.naukri.com इति प्रणालीं प्रयुज्य संगणकयंत्रं वृत्ति मुंबई नगरे अन्वेषय। http://www.naukri.com/udghatay। कीवर्ड क्षेत्रस्य कंप्यूटर ऑपरेटर च लोकेशन क्षेत्रस्य मुंबई टक्यन्तु। ततः सर्च बटन संकेतम् इति नुदतु। तत्पश्चात् परिणामः प्रकाशिष्यते। अधुना पूर्ण विश्वासोस्ति यत् भवान् अन्तर्जाल द्वारा कृषि सेवा योजने सम्बद्ध सूचनाः अधिगताः। चलतु एकस्मिन् क्रियाकलापे भागं भजामः। गीते अपि वयं विद्युतः दूरभाषस्य च प्रदेय धनपत्राणि अपि अन्तर्जालीय माध्यमेन प्रदातुं शक्नुमः। अवश्यम्। एतादृशः अन्तर्जालद्वारा वयं विद्युत् धनपञ्जीकरणार्थं प्रयोगं कर्तुं शक्नुमः। उपयुक्ताः सेवाः यथा विद्युत् जल वातिः दूरभाषसेवाः वर्तन्ते। अधुनावधि जगति अभिकरणानि पृष्ठविनैव धनशुल्क वैद्युतिक शुल्क सुविधा प्रददाति। एतेषां जीवनं बहु सुकरं सञ्जातम्। ऑनलाइन इति प्रणाल्याः शुल्क पञ्जीकरणं सुकरं भवति। वैद्युतिक शुल्कार्थं निम्नलाभाः वर्तन्ते यथा यात्रा दीर्घावलिषु समयः संचितं भवति। अभिलेख विलुप्त संभावना नैव भवति। उपयुक्त तिथि पर्यन्तं कर्तुं शक्यते। चतुर्विंशति होरासु कर्तुं शक्यते। शुल्क राशि अवश्यम अन्वीक्षेत। अधिकांशः विद्युत वितरण अभिकरणानां पार्श्वे राशिपत्राणां प्रदेय प्रक्रिया साक्षात्करणस्य सुविधा वर्तते। उदाहरणार्थं यदि भवान् दिल्लीं प्रतिवसति अथ च BSES राजधानी भवतः गृहे विद्युतापूर्तिः करोति तर्हि BSES राजधानी इति प्रणालीतः साक्षात् प्रणालीतः पञ्जीकर्तुं शक्नुमः। एवं प्रकारेण विद्युत् वितरण अभिकरण विद्युत् शुल्क पञ्जीकरणं कर्तुं शक्नुमः। भारतस्य केचन विद्युत् वितरणाभिकरणानि निम्नानि हं। चलतु अधुना अहं पश्यामि यत् भवान् BSES दिल्ल्यां अन्तर्जालीय प्रणालीतः विद्युत् शुल्कं कथं प्रदातुं शक्नोति। प्रप्रथमं BSES दिल्ली इत्यस्य वेब पृष्ठे www.bsesdelhi.com इत्यत्र गमय। अधुना पेमेंट ऑप्शन इत्यत्र गमय। अंतरजालीय प्रणालीतः शुल्क पंजीकरणार्थं डेबिट कार्ड अथवा क्रेडिट कार्ड अथवा नेट बैंकिंग इत्यस्य चयनं करोतु। निर्देशाः अवधानतया पठतु। पे नाउ इति विकल्पे नुदतु। अधुना प्रदत्तस्थाने स्वकीय CA इति संख्या टङ्कयतु। भवान् स्व CA संख्याक्रमं निज विद्युत् शुल्कस्य पत्रं प्रति दक्षिणहस्तोपरि द्रष्टुं शक्नोति। साम्प्रतं गो इति पिञ्जं नुदतु। अधुना शुल्क प्रदेय पृष्ठं आगमिष्यति। शुल्कं प्रदातुं डेबिट कार्ड अथवा क्रेडिट कार्ड इत्येतयोः चयनं करोतु। यदा भवान् प्रचेष्यति तदा शुल्क प्रक्रियाम् अनुसरेत्। नोट:
यदि भवान क्रेडिट कार्ड विकल्पः इति नुदतु, तत्पश्चात् त्वं क्रेडिट कार्ड विवरणः टक्यन्तु च शेष प्रक्रियाः समीचीनः। यदि भवान नेट बैंकिंग चयनं करोति, तत्पश्चात् त्वदीय शुल्कस्य भुक्तानमिति बैंक नुदतु। त्वदीय नेट बैंकिंग उद्घाटनम् तत्र त्वं शुल्कस्य भुक्तानम् इति इनपुट यूजर आईडी च पासवर्ड टक्यन्तु। साफल्य भुक्तानम् पश्चात् त्वं ट्रांजैक्शन रेफरेंस नंबर प्राप्त करोति। अग्रजे किं वयं चल दूरभाष यंत्रे अंतर्जालतः रिचार्ज इति धनाहरणं कर्तुं शक्नुमः? अवश्यमेव। एतदर्थं निज पूर्व धन प्रदान पूर्वकं प्रयुज्य चल दूरभाष यंत्रं धनाहरणार्थं निम्न पदान अनुसरेत्। प्रप्रथमं रिचार्ज इट नाउ इति वेब पटले गच्छतु। अधुना चल दूरभाष विकल्पे नुदतु। उपलब्धेषु विकल्पेषु सेवा प्रदातारं चिनोतु। तदनन्तरं स्वचल दूरभाष संख्या लिखित्वा कंटिन्यू इति पिञ्जं नुदतु। अधुना द्वयोः विकल्पयोः स्वयोजनानुसारं प्रभागस्य चयनं करोतु। धनाहरणराशिः प्रपूर्य कंटिन्यू इति पिञ्जं नुदतु। स्वचल दूरभाष संख्यातः सम्बद्ध सूचना दृश्यते। पुष्टिं कृत्वा त्रिषु विकल्पेषु एकं चिनुत। यदि भवान पंजीकृत उपभोक्ता वर्तते, पंजीकर्तुं च सज्जीभूतः नैव वर्तते, तर्हि कंटिन्यू एज गेस्ट इति विकल्पं नुदतु। यदि भवान पंजीकृत उपभोक्ता वर्तते, तर्हि साइन इन इति पिञ्जं नुदतु। यदि भवान पंजीकृत उपभोक्ता नास्ति, तर्हि आत्मानं पंजीकर्तुं रजिस्टर इति पिञ्जं नुदतु। यदि भवान कंटिन्यू एज गेस्ट इति नोदयति, तर्हि समीपवर्ती पटलं प्रकटितम्। अधुना भवान स्व सूचनां पंजीकारयतु, सबमिट इति पिञ्जं च नुदतु। अधुना शुल्कं प्रदेय विकल्पेषु एकं चिनुत। विकल्पं चित्वा बैंकानां सूचीयुता एका ड्रॉप डाउन इति पेटिका आगमिष्यति। उपयुक्त बैंकं चित्वा कंटिन्यू इति पिञ्जं नुदतु। अधुना शुल्क प्रदानस्य सारांशः प्रकटयिष्यति। पुष्टेः अनन्तरं प्रोसीड इति पिञ्जं नुदतु। अधुना स्वचित बैंकस्य पेमेंट गेटवे इत्यत्र पुनः दर्शयिष्यते। स्व यूजरनेम पासवर्ड इत्येतयोः प्रयोगं कृत्वा आवश्यक राशीन पंजीकारयतु। रोहन, साम्प्रतं त्वं निज दूरभाष यंत्रे www.rechargeitnow.com वेबसाइट इत्यत्र प्रयासः कुरु। अवश्यं अग्रजे। प्रथमः चरणः, अधुना रिचार्ज इट नाउ इत्यत्र गच्छतु। द्वितीयः चरणः, सेवा उपलब्धार्थं विस्तृत सूचनार्थं नुदतु। तृतीयः चरणः, योजनां चित्वा धन प्रतिपूर्त्यर्थं कंटिन्यू इति पिञ्जः नुदतु। चतुर्थः चरणः, कंटिन्यू एज गेस्ट इति चिनुत। पञ्चमः चरणः, चलदूरभाषयन्त्रस्य धन पंजीकरण विकल्पः चिनुत। षष्ठः चरणः, उपयुक्त बैंकं धन पंजीकर्तुं चिनुत। अग्रजे वयं पश्चात् राशिः देय चलदूरभाषयन्त्रस्य शुल्कं कथं प्रदातुं शक्नुमः? वयं पेटीएम इत्यस्य वेब पटलस्य प्रयोगं कृत्वा पश्चात् राशि देय चल दूरभाषस्य शुल्कराशिः दातुं शक्नुमः। केवलं एतानि पदानि अनुसरेत्। प्रप्रथमं पेटीएम इति वेब पृष्ठम् उद्घाटयतु। अधुना बिल पेमेंट्स इति टैब पिञ्जं नुदतु।
स्वपश्चात् शुल्क प्रदेय चलदूरभाषयन्त्रस्य शुल्कं प्रदातुं मोबाइल इति पिञ्जं नुदतु। इत्यत्र स्वचलदूरभाषसङ्ख्या प्रपूरयतु, तदा सञ्चालकं चित्वा शुल्कराशिः पञ्जीकारयेत्। तदनन्तरं प्रोसीड् इति पिञ्जं नुदतु। अधुना भवतः शुल्कप्रदानस्य संक्षिप्तविवरणं प्रदर्शयिष्यते। प्रोसीड् टु पे इति पिञ्जं नुदतु। अधुना पेटीएम् इत्यत्र सैन् इन् इति नुदतु। यदि भवान् नूतन उपयोगकर्ता वर्तते तर्हि स्वबैङ्कलेखम् उद्घाट्य तदा ईमेल संकेतम् अथवा चलदूरभाषसङ्ख्या पेटीएम् गुप्तसुरक्षाशब्दं प्रयुज्य सैन् इन्। गीते किं केवलचालितदूरदर्शनस्य शुल्कप्रदानमपि अन्तर्जालमाध्यमेन कर्तुं शक्यते? आम् पितृव्य, भवान् कर्तुं शक्नोति। अहं दर्शयामि यत् भवान् रिचार्ज् इट् नौ इति वेब् पृष्ठं प्रयुज्य DTH इत्यमुं कथं धनपूरणं कारयिष्यते। प्रप्रथमं www.rechargeitnow.com इति वेब् फलकम् उद्घाटय। अत्र आन्लैन् रिचार्ज् इति क्षेत्रान्तर्गतं त्रयः विकल्पाः प्रदर्शिताः। स्व DTH इत्यस्य धनपूर्त्यर्थं DTH पिञ्जं नुदतु, तदा DTH सेवाप्रदातुः नाम टङ्कय। अनुमन्यताम् यत् सेवाप्रदातुः रूपे टाटा स्काई इत्यस्य चयनं कृतम्। अधुना स्व उपभोक्ता सङ्केतसङ्ख्या पञ्जीकारयेत्। कण्टिन्यू इति पिञ्जं नुदतु। अधुना टाटा स्काई योजनायाः सारणी आगमिष्यति। विशिष्टपुटकस्य सञ्चालनार्थं धनपूरणराशिः पञ्जीकारयेत्, तदा कण्टिन्यू इति पिञ्जं नुदतु। अधुना DTH सम्बद्ध सूचनाः प्रकटयिष्यन्ति। एतस्य पुष्टिं कुरु। उपलब्धेषु विकल्पेषु एकं विकल्पं चिनुत। यदि भवान् पञ्जीकृत उपभोक्ता वर्तते अथ च पञ्जीकरणं कर्तुं नैव ईहते तर्हि कण्टिन्यू एज गेस्ट् इति विकल्पं नुदतु। यदि भवान् पञ्जीकृत उपभोक्ता अस्ति तर्हि साइन इन् इति पिञ्जं नुदतु। यदि भवान् पञ्जीकृत उपभोक्ता नैवास्ति परं स्वपञ्जीकरण कर्तुं समीहते तर्हि रजिस्टर् इति पिञ्जं नुदतु। यदि भवान् कण्टिन्यू एज गेस्ट् इति पिञ्जं नुदतु तर्हि पार्श्ववर्ती फलकम् आगमिष्यते। अधुना स्वसूचना पञ्जीकारयेत्, तदा सब्मिट् पिञ्जं नुदतु। अधुना शुल्कराशिः प्रदातुं विकल्पेषु एकं चिनुत। एकं विकल्पं चित्वा बैङ्कानां सूचीयुतं ड्रॉप डाउन बॉक्स इति पेटिका आगमिष्यति। उपयुक्त बैङ्कस्य नाम चित्वा कण्टिन्यू इति पिञ्जं चिनुत। अधुना शुल्कप्रदानस्य सारांशः प्रकटयिष्यते। पुष्टेः अनन्तरं प्रोसीड् इति पिञ्जं नुदतु। अधुना भवान् स्वचितस्य बैङ्कस्य पेमेण्ट् गेट्वे इत्यत्र पुनः निर्देशिष्यते। स्व उपभोक्तानाम् इति गुप्तसुरक्षित शब्दस्य च प्रयोगं कृत्वा आवश्यकराशिः पञ्जीकारयेत्। अहं विश्वसिमि यत् भवान् जनानां कृते शुल्क प्रपत्राणां राशिः प्रदानार्थं चलदूरभाषयन्त्र तारीय दूरदर्शन सञ्जाल धनपूरणं सुकरं भविष्यति। कथन्न अग्रजे, इदं बहूपयोगी वर्तते। आम् गीते, इयं सूचना तु निश्चितरूपेण अस्माकं बहुमूल्यं समयं संरक्षिष्यति। बहु शोभनम् अग्रजे, चलतु अधुना पुनरावृत्त्यर्थम् एकस्मिन् गतिविधौ भागं भजाम। गीते, किं भवती माम् अन्तर्जाले रेलयानानां बसयानानां च यात्रानुमतिपत्राणाम् आरक्षणं कथं भवेत् इति प्रदर्शयितुं शक्नोति?
अवश्यं पितृव्य अधुना भवते रेलयात्रापत्रार्थम् अवलीषु प्रतीक्षाकरणस्य आवश्यकता नैव वर्तते। वेब फलकमाध्यमैः रेलयान यात्रापत्राणां पञ्जीकरणम्। वेब फलकमाध्यमेन अन्तर्जालमाध्यमेन रेलयात्रापत्राणाम् आरक्षणं भवितुम् अर्हति। प्रप्रथमं वेब ब्राउजर इति प्रणालीम् उद्घाटयतु, अथ च एड्रेस बार इत्यत्र नुदतु। प्रदत्तस्थाने स्व उपयोक्तानां गुप्त सुरक्षित शब्दं विलिख्य लॉगिन इति नुदतु। यदि वर्तमान उपयोक्ता नास्ति चेत् साइन अप संपृक्तौ गच्छतु, तत्र च उपयोक्तुः नाम सुरक्षा शब्दांश्च लिखतु। एकवारं यदा भवान् लॉगिन करोति तदा इदं पटले दृश्यते। निज यात्रापत्रं आरक्षितुं प्लान माई ट्रेवल इत्यत्र फ्रॉम ड्रॉप डाउन विकल्पे नुदतु। अत्र भवता यात्रारम्भस्य स्थात्रस्य नाम यात्रासमाप्तेश्च स्थात्रस्य नाम लेखनीयम्। उदाहरणार्थं यदि भवान् बेङ्गलोरतः चेन्नईं गन्तुम् ईहते तदा भवान् फ्रॉम इति सूच्यां बेङ्गलोर लिखतु, टू इत्यत्र च चेन्नई लिखेत्। तत्र स्थानयोः भवान् स्थासनानां कूट संख्यामपि लेखितुं शक्नोति। सम्प्रति डेट वर्गे कालन्धरतः यात्रायाः तिथिं चिनोतु। सम्प्रति टिकेट टाइप इत्यत्र गत्वा विकल्पद्वये एकं विकल्पं चिनोतु। प्रथम विकल्पः आई टिकेट इत्यस्य, द्वितीय विकल्पश्च ई टिकेट इत्यस्य अस्ति। ई टिकेट एव भवान् वैद्युतिक यात्रानुमति पत्रत्वेन प्रिंट माध्यमेन सम्प्राप्य यात्रां कर्तुं शक्नोति। आई टिकेट भौतिकं पत्रं यच्च भवान् अन्तर्जालीय आरक्षणानन्तरं कतिपय दिनानां अनन्तरं प्राप्नोति। सम्प्रति कोटा श्रेणी क्षेत्रीय विकल्पान् चिनोतु। अत्र हि विकल्पत्रयं वर्तते, सामान्यं ताकालिकं महिला चेति। सामान्यश्रेण्यां कश्चिदपि यात्रां कर्तुं प्रभवति, तात्कालिकं च रेलयानस्य प्रस्थानात् एकदिवसपूर्वम् आरक्षितुं शक्यते। कोटा इति महिलाभ्यः आरक्षितं भवति। बुक इति विकल्पे प्रणोदने इदं पुनः भवन्तं तस्मिन् पृष्ठे निर्देशितं करिष्यति यत्र भवता यात्रा सम्पादनाय यात्री विवरणं भरणीयं भवति। एकस्मिन् ई टिकेट यात्रापत्रे आधिक्येन षड् यात्रिणः यात्रां कर्तुं शक्नुवन्ति। बॉक्स इत्यत्र विवरणं सम्पूर्य नेक्स्ट इति पिञ्जं नुदतु। सम्प्रति भवान् आरक्षणस्य विवरणं द्रष्टुं शक्नोति। प्रदर्शितविवरणानि अन्वीक्षतां भवतोऽनुकूलमस्ति न वा। इदं हि कोटा उपलब्धतामपि प्रदर्शयति, सहैव भवता देयं धनमपि सेवाशुल्कमपि दर्शयति। पितृव्य सम्प्रति भवान् IRCTC वेब फलकं प्रयुज्य दिल्लीतः पटनायाः शयन श्रेण्याः यात्रानुमतिपत्रस्य आरक्षणार्थं प्रयत्नं करोतु। पूर्णतो दृशा विश्वसिमि यद् अहम् एतत् कर्तुं शक्नोमि। चरणः IRCTC इति स्वकीय लेखाङ्कने इति वेब पटलं नुदतु। द्वितीयः चरणः स्वीय यात्रा सूचना प्रपूरयतु, यात्रा दिनांकः प्रपूरयतु। तृतीयः चरणः सेलेक्ट पिञ्जः नुदतु, प्रस्तुतायाः सूच्याः उपलब्धता अनवीक्षयतु। चतुर्थः चरणः बुक नाउ इत्यत्र यात्री सूचनां नुदतु।
पञ्चमः चरणः दूरभाषयन्त्रस्य संख्या पञ्जीकारयेत्। षष्ठः चरणः नेक्स्ट् इति पिञ्जः नुदतु। सप्तमः चरणः धनपञ्जीकरणविकल्पः चिनुत। अग्रजे, किमहं दूरभाषद्वारापि अन्तर्जालीययात्रानुमतिपत्रम् आरक्षितुं शक्नोमि? आम् रोहन, भवान् जङ्गमदूरभाषद्वारा टेब्लेट् द्वारा चापि रेलयात्रानुमतिपत्रम् आरक्षितुं प्रभवति। IRCTC एप् तन्त्रं विना शुल्केनैव दूरभाषे अवतारयितुं शक्यते। तन्त्रमेतत् एण्ड्रायड् दूरभाषेण साकं विण्डोज् दूरभाषेषु अपि उपलभ्यते। एण्ड्रायड् दूरभाषस्य प्रयोगं कृत्वा यात्रानुमतिपत्रम् आरक्षितुं निम्न पदक्षेपाणाम् अनुसरणं करोतु। सर्वप्रथमं प्ले स्टोर्तः IRCTC एप् तन्त्रम् अवतारयतु। तत्तन्त्रम् उद्घाट्य उपयोक्तुः नाम सुरक्षाशब्दांश्च प्रयोज्य लॉगिन् करोतु। सफलतापूर्वकं लॉगिन् अनन्तरम् इदं प्रकटीभवति। यात्रानुमतिपत्रम् आरक्षणार्थं टिकेट् इन्क्वैरी विकल्पं नुदतु। सम्प्रति प्लान् मै ट्रेवल् विकल्पः आयास्यति, यत्र भवता अपेक्षानुकूलं विवरणं प्रदेयम्। उदाहरणार्थं प्रस्थानस्रोतः गन्तव्यम्, यात्रातिथिः, श्रेणी, कोटा, यात्रानुमतिपत्रस्य प्रकारः। तदा अधस्तात् रेलयानानां सूची विकल्पे प्रणोदतु। सम्प्रति भवतः आवश्यकतानुरूपं रेलयानानां सूची प्रदर्शयिष्यते, तेषु कश्चिदेकः चेयः। सम्प्रति यात्री आवेदनपत्रं प्रकटीभविष्यति। यात्रायाः विवरणं पञ्जीकारितुं एड् पैसेंजर् इत्यत्र नुदतु। यात्रिणः सूचना पञ्जीकरणानन्तरं एड् इति पिञ्जं नुदतु। तदा पैसेंजर् सक्सेस्फुल्ली एडेड् इति सन्देशः आयाति। यात्रायाः विवरणं पत्रशुल्कं च ज्ञातुं कण्टिन्यू पिञ्जः नोदनीयः। अधुना यात्रायाः विवरणं यात्रानुमतिपत्रशुल्कं च प्रदर्शितं भविष्यति। विवरणं समीक्षतां पुनः उपलब्धविकल्पेन शुल्कदानाय मेक् पेमेण्ट् इति पिञ्जं नुदतु। शुल्कदानस्य विशिष्टविधेः, बैङ्कस्य च चयनानन्तरम् इदं स्वचालितरूपेण तस्य बैङ्कस्य प्रदेयपृष्ठे गमिष्यति। अधुना प्रदेयशुल्कस्य साफल्यानन्तरम् इदं स्वचालितरूपेण IRCTC इत्यस्य वेब् फलके पुनः निर्दिष्टं भविष्यति। भवतः यात्रानुमतिपत्रं च आरक्षितं भविष्यति। गीते, किं त्वम् अन्तर्जालीयं बसयानयात्रानुमतिपत्रमपि आरक्षितुं प्रभवसि? नूनमेव बहूनि एतादृंशि अभिकरणानि सन्ति येषां द्वारा बसयानस्य अनुमतिपत्रमपि अन्तर्जालद्वारा भवता आरक्षयितुं शक्यते। कृपया प्रदर्शयतु यद्वयं कथम् एतत् कर्तुं प्रभवामः। अस्तु, पूर्वं वयं कतिचित् प्रसिद्धान्तर्जालीय पोर्टल् व्यवस्थानां विषये जानीमः, याश्च सौविध्यमिदं सुलभीकुर्वन्ति। काश्चन अन्तर्जालीयाः पोर्टल् व्यवस्थाः यासां माध्यमेन भवान् निज बसयान यात्रानुमतिपत्रम् आरक्षितुं शक्नोति। redbus.in, travelyari.com, bookbusnow.com, abhibus, seatselect.in, simplybus, egoji.com आदि यद्द्वारा भवान् निज बसयान यात्रानुमतिपत्रम् आरक्षितुं शक्नोति। सर्वाधिकप्रसिद्धा पोर्टल् व्यवस्था अस्ति redbus.in इति, यस्य पार्श्वे प्रतिशतं 65% अपि अधिक आपणस्य अंशाः सन्ति। सम्प्रति तान् उपक्रमान् पश्यामः यद्द्वारा redbus पोर्टल् व्यवस्थां प्रयुज्य यात्रानुमतिपत्रम् आरक्षितुं शक्नोति।
प्रप्रथमं www.redbus.in इति लॉगिन करोतु। पुनः फ्रॉम टू डेट ऑफ जर्नी चेति विकल्पानां चयनं करोतु। ततः सर्च बसेस इति विकल्पं नुदतु। सम्प्रति अन्वेषणस्य परिणाम पृष्ठे आरक्षणाय उपलब्ध आसनानां विवरणं द्रष्टुं शक्यते। यात्रा, बसयान प्रकारः, सौविध्य प्रस्थान, अवतरणयोः समयः चेति स्थानानुकूलं परिणामान् चिनोतु। आसनानि पश्यन्तु, तस्मिन् नोदनं करोतु। यद् भवान् आरक्षितुम् इहते ततश्च आरोहण अवतरणयोः स्थानयोः चयनं करोतु। कंटिन्यू पिञ्जं नुदतु। सम्प्रति वैयक्तिकं विवरणं भरतु। यदि भवतः पार्श्वे ऑफर कार्ड पणकपत्रं चास्ति चेत् तस्य प्रयोगं करोतु। अधुना वेब फलके प्रदर्शित अन्तर्जालीय शुल्क प्रदानस्य विधासु कामपि एकां प्रचीय शुल्कं प्रयच्छतु। डेबिट कार्ड क्रेडिट कार्ड द्वारापि शुल्क प्रदानाय इदं विंडो फलकं वर्तते। अन्तर्जालीय बैंक द्वारा शुल्क प्रदानार्थं इदं विंडो फलकं अस्ति। रेड बस वेब फलक द्वारा दिल्लीतः हरिद्वार पर्यन्तं यात्रानुमति पत्रं आरक्षितुं प्रयतताम्। आम्, अहं कर्तुं शक्नोमि। स्टेप 1, रेड बस वेबसाइट उद्घाट्य। स्टेप 2, फ्रॉम क्षेत्रस्य दिल्ली च टू क्षेत्रस्य हरिद्वार टक्यन्तु। स्टेप 3, डेट ऑफ जर्नी इति नुदतु। स्टेप 4, सर्च बसेस इति नुदतु। तत्पश्चात वाहन विवरणः दृश्यन्तु। स्टेप 5, चयनीय वाहन इति व्यू सीट नुदतु। स्टेप 6, सीट इति नुदतु। तत्पश्चात आवश्यकतानुसारः बोर्डिंग पॉइंट चयनं करोतु। स्टेप 7, कंटिन्यू बटन इति नुदतु। तद एकः फॉर्म दृश्यते। स्टेप 8, त्वदीय निजी जानकारी टक्यन्तु च। किमहं रेड बस एप तंत्र द्वारा जंगम दूरभाषे अंतरजाल द्वारा यात्रानुमति पत्रम आरक्षितुं शक्नोमि? रेड बस एप तंत्रम स्थापनीयं भविष्यति। एतदर्थं अधोदत्त क्रमं अनुसरतु। सर्वादौ प्ले स्टोर इत्यत्र गत्वा रेड बस एप गवेषयतु। एतच्च निज दूरभाषे स्थापयतु। यदा एप तंत्रस्य स्थापना सम्पूर्णा स्यात् तदा तंत्रमेतत् प्रवर्तयितुं उद्घाटयेत्, ततश्च आरक्षणं प्रारभेत्। सम्प्रति प्रारम्भः गन्तव्यं च फ्रॉम टू इत्यनयोः पञ्जीकरोतु। यदा भवान् प्रारम्भं गन्तव्यं च पञ्जीकारयिष्यति तदा कालन्धरतः तिथिचयनं कृत्वा सर्च बसेस इति पिञ्जं नुदतु। सम्प्रति आसनं चिनोतु। प्रस्थानस्य विवरणं पञ्जीकरोतु। पुनः कंटिन्यू बुकिंग इति पिञ्जं नुदतु। अधुना निज सम्पर्क विवरणं नाम, ईमेल संकेतः, सम्पर्क संख्या, आयुः, लिंगं चेति प्रपूर्य पुनः कंटिन्यू बुकिंग पिञ्जं नुदतु। सम्प्रति उपलब्ध विकल्पेषु एकं उपयुज्य शुल्क प्रदानं करोतु। तर्हि इत्थं भवान् अन्तर्जाल द्वारा यात्रानुमति पत्रं आरक्षितुं प्रभवति। धन्यवादाः अग्रजे। इदं बोधनम् अस्मभ्यम् अतीव सहायकं सेत्स्यति। चलतु सम्प्रति इमं क्रियाकलापं निरीक्षामहे। गीते, अत्र अस्माकं ग्रामे जनेभ्यः नवीनतम प्राशासनिक योजनानां विषये ज्ञानं न मिलति। किम् एतद् विषये अन्तर्जालम् अस्माकं साहाय्यं कर्तुं शक्नोति? नूनं पितृव्यमहोदय, भारत प्रशासनं केन्द्र राज्य स्तरयोः नागरिकेभ्यः अन्तर्जाल द्वारा विभिन्नाः सूचनाः सम्प्रापयति, येन हि वैद्युतिक प्रशासनं सफलितं भवेत्।
भवान् एतान् निरीक्षितुम् अन्तर्जालस्य प्रयोगं कर्तुं शक्नोति। चलतु एकस्मिन् क्रियाकलापे।